प्रियबालाः नमस्ते। अधुना वयम् अयनम् इति संस्कृतपाठ्यपुस्तकस्य चतुर्दशं पाठं पठामः। अस्मिन् पाठे अपि आरम्भे एकः श्लोकः अस्ति, तस्य उच्चारणं कुर्मः। अग्रे अक्षराणि न सन्ति, अत्र तु संख्याः सन्ति। वयम् अत्र संख्यानां पठनं कुर्मः। ब्रह्मार्पणं ब्रह्महविः, ब्रह्माग्नौ ब्रह्मणाहुतं, ब्रह्मैव तेन गन्तव्यं, ब्रह्मकर्मसमाधिना। इदानीं संख्यां पठामः। अस्तु। एकम् एकम् एकम्। द्वे द्वे। त्रीणि त्रीणि। चत्वारि चत्वारि। पञ्च पञ्च। षड् षड्। सप्त सप्त। अष्ट अष्ट। नव नव। दश दश। मित्राणि, अस्मिन् पाठे वयम् एकतः दश पर्यन्तं संख्याः ज्ञातवन्तः। संख्यानाम् अभ्यासं कुर्वन्तु। पुनः मिलामः। धन्यवादः।